अथ प्रथमोऽध्यायः रसायन अध्याये प्रथमपादः अथातोऽभयामल्कीयं रसायनपादं व्याख्यास्यामः इति हस्माः भगवानात्रेयः चिकित्सितं व्याधिहरं पथ्यं साधनौषधं प्रायश्चितं प्रशनं प्रकृतिसापनं हितं विद्यात् भेषजनामानि भेषजं द्विविधं च तत् स्वस्थौषष्करं किञ्चित् आर्तस्य रोगनुत् अभेषजं च द्विविधं बाधनं सानुबाधनं स्वस्थौषष्करं यत्तु तदवृश्यं तद्रसायनं प्रायेण रोगाणां द्वितीयं प्रशमे मतं प्रायः शब्दो विशेषार्थो युवयाच्युतं दीर्घम् आयु स्मृतिं मेधा आरोग्यं तरुणं वय प्रभावर्णस्वरोदार्य देहेन्द्रियबलं परं पाकसिद्धिं प्रणतिं कान्तिं लभते न रसायनात् लाभोपायो हि सस्तानां रसादिनां रसायनम् अपत्यसन्तानकरं यत् सत्यं सम्प्रहर्षणं वाजीवादिबलो येन याते प्रतिहत श्रियः भवत्यप्रियस्त्रीणां येनोपचीयते चीर्यतोऽपि क्षयं शुक्रं फलवत्येन दृश्यते प्रबुद्धशाखसाखीव येन चेत्यो यथा महान् भवति चर्यो बहुमत प्रजानां सुबहु प्रज सन्तान्मूलं येनेह प्रीत्य चानन्त्यम् अश्नुते यशः श्रियं बलं पुष्टि वाजीकरणमेव तत् स्वस्योजस्करं त्वतेत् विविधं प्रोक्तमौषधं यद् व्याधिनिधात्करं वक्ष्यते तच्चिकित्सते चिकित्सार्थं नेतावान् विकाराणां यद् औषधं रसायनविधिश्चाग्रे वाजीकरणमेव च अभेषजमिति ज्ञेयं विपरीतं यद् औषधं तद् सेव्यं निषेव्यं तु प्रवक्ष्यामि यद् औषधं रसायनां द्विविधं प्रयोगं ऋषयो विदुः कूटिप्रावेशिकं चैव वातात्मिकमेव च कूटिप्रावेशिकशादो विधिः सम्पूपदिश्यते नृपवेद्यद्विजातीनां साधूनां पुण्यकर्मणां निवाते निर्भये सस्ते प्राप्योपकरणे पुरे दिशि पूर्वोत्तराश्यां च सुभूमो कारयेत् कुटीं विस्तारोत्थितसम्पानां त्रिगर्भा सूक्ष्मलोचनां घनभीति मृदुशोखां सुस्पष्टां मनसः प्रियां शब्दादीनां शस्तानाम् अगम्यां श्रीविवर्जिताम् इष्टोपकरणोपेतां सच्च वेद्योषधि द्विजाम् अथोद्गयने शुक्ले तिथि नक्षत्र पूजिते मुहूर्तकर्णोपेते प्रशस्ते कृतवापन घृति स्मृति बलं कृत्वा शतधनान् समाहित विधूयमानसन्दोषान् नेत्रीं भूतेषु चिन्तयन् देवताः पूजयित्वा गरे द्विजातिश्च प्रदक्षिणं देवगुरो ब्राह्मणं कृत्वा ततस्तां प्रविशेत् कुटीं तस्यां संशोधने शुद्ध सुखी जातबल पुनः रसायनं प्रयोजित तत् प्रवक्ष्यामि शोधनं हरितिकानां चूर्णानि सेन्धव आमलके गुणं वचाविडङ्गरजनीं पिपली विश्वभेषजं पिबेदुष्णाम्बूनां जन्तुस्वेदोपादित तेन श्रुतिशरीराय कृतसंसर्जनाय च श्रीरात् यावकं दध्यात् पञ्चाहं वापि सर्विषा सप्ताहं वा पुराणस्य यावसुते सुवचस शुद्धघोष्णं तु त्वं ज्ञात्वा रसायनम् उपचारेत वयः प्रकृतिसात्म्यज्ञो यौगिकं यस्य यद् भवेत् हरितकीं पञ्चरसाम् उष्णां लवणां शिवां दोषानुलोमीं लघ्वीं विद्यादीपनपाचनीम् आयुष्यां पौष्टिकीं धन्यां भयशसापनि परां सर्वरोगप्रशमनीं बुद्धि इन्द्रियबलप्रदाम् कुष्ठं गुल्मम् उदावर्तं शोषं पाण्डुआमयं मदम् अशाशीघ्रणी दोषां पुराणां विषमज्वरं हृदरोगं शशिरोग अतिसारम् अरोचकं काशं प्रमेह आनाहं लीहानम् उदरं नवं कफ प्रशेकं वैश्वर्य देवण्य कामलां कृमीन् शवतूतमेकं छर्दीम क्लेम्यम् अङ्गावसादनं स्रोतो विबन्धान् विविधान् प्रलेपं हृदयोरशु स्मृतिबुद्धिप्रमोहं च जये शीघ्रं हरितकी अजीर्णो वृक्षभूषः श्रीमध्यविषकर्षिता सेवेरन्न अभयामेते श्रुतृष्णोष्णादिताश्रये तान् गुणस्तानि कर्माणि विद्यातामल्किष्वपि ज्ञानयुक्तानि हरितक्या विपर्यस्य तु विपर्ययः अतश्चामृतकल्पानि विद्यात् कर्मभिरीदृशैः हरितकीनां शस्यानि विशक आमलकस्य च औषधीनां पुरा भूमि हिमवाच शैलसतम् तस्मात् फलानि तज्जानि ग्राह्य कालजानीतु आपूर्णरसवीर्याणि काले काले यथाविधि आदित्यपवनछाया सलिलपीडितानि च यान्यझक्तान्यपूतीनि निवृणान् गदानि च तेषां प्रयोगं वक्ष्यामि फलानां कर्म च उत्तमं पञ्चानां पञ्चमूलानां भागान् दश फलोन्मितान् हरितकीसहस्रं च त्रिगुणाम्लकं नवं विदारिगन्धां बृहतीं कृष्णपर्णी निगदिकां विद्याद्विदारिगन्धाढ्यं स्वद्रष्टा पञ्चमं गणं बिल्वाङ्गनीमन्तशोनाकं काश्मर्यं मथ पाटलां पुनर्नवां सुर्पपर्ण्यो वला एण्डमेव च जीवकरुषभगो मेधां जीवन्ति शशतावरीं शरेषु दर्भकाशानां शियलीनां मूलमेव च तृतीयेषां पञ्चमूलानां पञ्चानाम् उपकल्पयेत् भागान् यथोक्तास्तत्सर्व साध्यं दश गुणं ऋषि
दशभागौ शेषं तु उत्तं तं ग्राह्येदृशं हरितकीश्च तां सर्वाण्यआमकानि च तानि सर्वाण्यस्थीनि फलान्यपोथ्यकूर्शने विनीय तस्मिन् निर्यूहे चूर्णानि मानि धापयेत् मण्डुपर्याः पीपल्या शङ्खपुष्पा लवश्य च मुस्तानां सविडङ्गानां चन्दन अगरुणोस्तथा मधुकस्य हरिद्राया वचाया कनकस्य च भागाश्च चतुष्फलान् कृत्वा सूक्ष्म एलाय त्वचस्तथा शीतोपलाशहर्षं च चूर्णितं तुलयाधिकं तेलस्य तटयार्कं तत्र दध्यात् त्रीणि च शर्पिष्य साध्यमुदुम्बरे पात्रे ततः शर्कमृदुनाग्निना ज्ञात्वा दग्धं च शीतं शूद्रेण संसृजेत् श्रोत्रं प्रमाणं स्नेहार्थ ततः शर्वं कृतभाजने तिष्ठे समूर्छितं तस्य मात्रां काले प्रयोजयेत् या नोपरुन्ध्यात् आहारमेकं मात्रा जराप्रतिं षष्टिकभयेषा चात्र जीर्णे भोजनमिष्यति वेखानश बालाखिल्यास्तथा चाने तपोधनाः रसायनमिदं प्राश्यं बुभूर्मितायुषः मुक्त्वा जीर्ण वपुश्चाग्र्य मवापुस्तरुणं वय विततन्द्राक्लमश्वासा निरातङ्गा समाहिता मेधा स्मृतिबलोपेताः क्षीरधातरं तपोधना ब्रह्मतपो ब्रह्मचर्य चेरुश्चान्त्यनिष्ठया रसायनमिदं ब्रह्मम् आयुष्कामय प्रयोजयेत् दीर्घमायुवयश्चाग्रयं कामाश्चिष्टान् समश्नुतेति ब्रह्मरसायनं यथोक्तान् गुणानाम् आम्लकानां सहस्रं पिष्टस्वेदनं विधीनां पयश उष्णानां शुसिन्नम् अनाथपशुष्कं वनस्पतिचूर्णयेत् तदाम्लकसहस्रस्वरशपरिपीतं स्थिरा पुनर्निवाजीवन्ती नाकला ब्रह्मसुवर्चला वण्डुपर्णिशतावरे शङ्खपुष्पीपल्लीवचाविडङ्ग स्वयं गुप्ता मृदा चन्दनागरो मधुकपुष्पोत्पलपद्ममालती युवती युथिका चूर्णाष्टभागा संयुक्तं पुनर्नागबला सहस्रफलस्वरसपरिपीत मनातप शुष्कं द्विगुणित शर्पीषा वा शूद्रशर्पीषा वा शूद्रगुडाकृतिं कृत्वा शुचौ दृढे घृतभाविते कुम्भे भस्मरा शेरधः स्थापयेत् दन्तभूमे पक्षं कृतरक्षाविधानम् अर्थं वेदं विदा पक्षात्ये च उद्घृत्य कनकरजताम्रपर्वालकालायश चूर्णाष्टभागसंयुक्त अर्धकर्ष वृद्धया यथोक्तेन विधिना प्रातः प्रातः प्रयोच्चारो अग्निबलम् अभीक्ष्यं जीर्णे च षष्टिकं पयसा सशर्पीकम् उपसेवमानो यथोक्तान् गुणान् समश्नुत इति भवन्ति चात्र इदं रसायनं ब्रह्मं महर्षिगणसेवितं भवत्यरोगो दीर्घायुः प्रयुज्यानो महाबल कान्तः प्रजानां शित्यार्थ चन्द्रादित्यसमहृदि श्रुतं धार्यते सत्वम् आशचाश्य प्रवर्तते धरणीधराशारश्च वायुना समविक्रम श भवत्य विषं चास्य गात्रे सम्पद्यते विषम् इति द्वितीयब्रह्मरसायनं बिल्वोऽग्निमन्थशो न काश्मर्या पाटलैवला पण्यश्च तस्य पिपल्या स्वदृष्टां बृहती द्वयं शृङ्गी तामल्की द्राक्षा जीवन्ती पुष्करागुरु अभया चामृतारुद्धि जीवकरुषभकोषटी मुस्तं पुनर्नवा मेधा स एलाचन्दम् उत्पलं विदारी वृषमूलानि काकोली काकनाशिका येषां फलोन्मितान् भागा शतान्या आमलकस्य च पञ्चदध्यात् एकध्यं जलधूने विपाचयेत् ज्ञात्वा गतरसानीतान् औषधान्यधतं रसं तच्चामलकमुद्धृत्य निष्कुलं तेलशर्पिषो फलत्वादशके दृष्ट्वा तत्त्वाचार्धतुलाम्बिषक् मत्स्यपिण्डिकयाः पुतया लेहवत्साधुषाधे षट्फलं मधुं शात्र सिद्धशीते प्रदापयेत् चतुष्फलं तु गाशीर्या पिपली द्विफलं तथा फलमेकं निदधाच्च त्वग एलापत्रकेशरात् नित्यं च मन्त्राशः परमुक्तो रसायन काशश्वासहरश्चैव विशेषणोपदिश्यते क्षीणशतानां वृद्धानां बालानां चङ्गवर्धन श्वरक्षयम् उरोरोगं व्रतरोगं वातशोणितं पिपाशामुद्रशुक्रशोत्स्थान दोषाश्चापि कर्षति अस्य मातरं पुयच्यत योपरुन्ध्यान भोजनम् अस्य प्रयोगच्च मनः सुवृद्धोऽभूत् पुनर्युवा मेधां स्मृतिकान्तिम नामयत्वमायुप्रकर्षबलमिन्द्रियाणां स्त्रीशुक्रः शुपरमग्निवृद्धिं वनप्रसादं प्रवन अनुलोम्यं रसायनशास्य नरः प्रयोगा लभते जीर्णोऽपि कुटिप्रवेशात् चराकृतं रूपमपाश्य शर्म विधतिरूपनवयोनश्य इति च वनप्राशः अर्थात् आमलक हरितकीनाम् आमलकविभितकानां हरितकीविभितकीनाम् आमलक हरितकीविभितकानां पापलाशत्वग वन तद्धानां मृदा अवलिप्तानां कुकूलके स्विन्नां कूलकानां फलसहस्रम् उलूखले सम्पोत्य दधिघृतमधुपललतेल शर्करा सम्प्रयुक्तं भक्ष्येदन् अन्नभुक्य यथोक्तेन विधिना तस्यान्ते व्यवागूतिभिः प्रत्यवस्थापनम् अभ्यङ्गोत्सादनं शर्पीशाय चूर्णेश ययं च रसायनप्रयोगप्रकर्षो द्विस्वावद् अग्निबल ममीक्षमीक्ष्य प्रतिभोजनं युषेण वयशावातष्टिकः सशर्पिकः अतः परं यथाशुकविहारः कामभक्ष्यः स्यात् अनेन प्रयोगेन ऋषयः पुनर्युवत्वमवाप्नुः बुभुव
चानेकवर्षौ शतजीवनो निर्विकारः परं शरीरबुद्धीन्द्रियबलसमुदिताश्चास्यन्त्यनिश्चया तपः इति चतुर्थाम्लकरसायनं हरितकीनाम्लकपिपीतकपञ्च मूले निर्यूहे पिपीली मधुमधुक काकोली क्षीरकाकोली आत्मगुप्ता जीवकरुषभग क्षीरशुक्लाकल्कसंप्रयुक्तेन विधारिस्वरस्येन क्षीरष्टगुणसंप्रयुक्तेन च शर्वीशः कुम्भं साधयित्वा प्रयुज्यानोऽग्निबलसमां मातरां जीर्णे च क्षीरशर्पीभ्यां शाले षष्टिक उष्णोदक अन्नोपान अश्नजराव्याधिः पापाभिचारव्यवगतभ्यः शरीरेन्द्रियबुद्धिबलं तूलम् उपलभ्य प्रतिहत सर्वारम्भः परम् आयुराप्नुयात् इति पञ्चमो हरितकीयोगः हरितक्याम्लकविविधक हरिद्रासीराबलाविडङ्गामृतवल्ली विश्वभेषज मधुकपिपीली सोमवर्गसिद्धेन शीर्षपीशा मधुशर्कराभ्यामपि च सन्नि आमलकस्वरशतपरिपीत आमलकचूर्णम् आमयचूर्ण चतुर्भागसंप्रयुक्तं पाणितलमात्रं प्रातः प्रातः प्राश्य यथोक्तेन विधिनाशायं मुदकृष्णेन पयशा वाशर्विकः शाले षष्टिकानम् अश्नीयात् परिवर्षप्रयोगादस्य वर्षशतं जलं वयतिष्ठति श्रुतमवशिष्यते सर्वामयाः प्रशाम्यन्ति विषं विषं भवति गात्रे गात्रमश्मवत्सिरि भवति अदृश्यो भूतानां भवति इति षष्ठो हरितकी योगः यथा अमराणाम् अमृतं यथा भोगवतं शुधा तथा हवनं हर्षिणां रसायनविधिः पुरा न जरां न च दौर्बल्यं नातुर्यनिधनं न च जग्मु वर्षसहस्राणि रसायनपराः पुरा न केवलं दीर्घमिहायुरश्नुते रसायनं यो विधिविनिश्चिते रतिं स देवर्षि निषेवितां शुभां प्रपद्यते ब्रह्मतथेति चाक्षरम् अभयामल्कियस्मिन् षड्योगाः परिकीर्तिता रसायनां सिद्धनाम आयुर्येरनुवर्तते इति अग्निवेशकृते तन्त्रे चरकृति संस्कृते चिकित्साहानि रसायनाध्याये अभयामल्कियो नाम रसायनपादः प्रथमः।